प्रसवसे तुराय प्रयोनहम् स्तोमम् माहीनाय तीषमायाद्रीगमवो हमिन्द्राय ब्रह्माणि रातकामा अस्मायुधः प्रजायिभप्रयम् दिभराम्याम् घोषम् बाधे सुभक्ति इन्द्राय हृतामनसामनीला प्रत्नाय पत्ये धियो मर्जयन्त अस्मायुधत्यमुपमम् स्वर्षाम् भराम्याम् घोषमास्येन निष्ठमच्छोत्तिभिर्मदीनाम् सुवृत्तिभिः सूरिम्बावृदद्भिः अस्मायुधस्तोमम् सम्मीना विरथन्नतष्टे वतत्सीनाय गिरस्तगिर्वाहसे सुभक्तीन्द्राय विश्वमिन्मम् मे धीराय अस्मायुधसक्तिमिवस्रभस्येन्द्रायार्कम् जिह्वा आसमञ्जे शीलम् दानौकसम्बन्धध्ये पुराङ्घोर्तश्रवसम् धर्माणम् अस्मायुधस्पष्टा दक्षद्भद्रम् स्वस्तमम् सर्या अम्रणाय वृत्तस्य चिद्विदत्तेन मर्मातु जन्नीसानस्तु जताकीयेधाः अस्येषु मातुः समानेषु सद्यो महः पितुम्बापिबाञ्चार्वन्नाः गायद्विष्णुः पचतम् दयीयाद्विध्यत्वराहम् गिरो अद्रिमस्ता अस्मायुधग्नास्त्यदेवपत्नीरिन्द्रायार्कमहिगत्यवूः परिद्या वा पृथिवीजभ्रमुर्मीलाश्च ते माहिमानम् वरिष्ठः अस्ते देव प्रवीलिते महित्वम् दिवस्पृथिव्याः पर्यन्तरिक्षात् स्वरालिन्द्रोदमा विश्वगोत्रस्वरिरमत्वमवक्षेरणाय अस्ये देव समसा सुगन्धम् मृगश्चद्वज्रेण वृत्रमिन्द्राः प्राणा अवनीरमुञ्चदभिश्रवो रावणे सचेताः अस्येकच्चेकदानन्दसिन्धवः परियद्वज्रेण श्रीमयच्छते ईशानगद्धातुषेण धस्यम् दुर्वीताये गाधम् दुर्वणिष्ठः अस्मायुधप्रभारातु तु जानो वृत्राय वज्रमीशानक्तियेधाः ॐ नपर्वविराजातिरस्तेष्यन्नन्नाः सर्वाम् चरद्भिः अस्ये दुःप्रभ्रूहि पूज्यानि तुरस्य कर्माणि नव्यामुक्तैः यजुष्णानायुधानि भाजमानो निरिणादिशत्रून् अस्येतो भिया गिरयश्च दृढाद्या वाच भूमा जननस्तु जे वेनश्च जोगुमानभोनिम् सद्यो भूमद्वीर्याय नोधाः अस्मायुधत्यदनुदायेषामे भोजद्भग्ने भूरेरीशानः एतदं सूर्ये वस्तुधानम् दुर्वस्येन श्रीमावतीन्द्राः देवादेहादियोजनासु वृत्तीन्द्रब्रह्माणि गोतमासो अक्रन् ऐषो विश्ववेशसन्धियम् प्रातर्मक्षो द्यावसुज्जगम्यात्
महेशवसानाय दूषमान् घोषम् गर्वाणसे अङ्गिरस्वते धृतिर्वदरिग्मयायार्चामात्रम् नरे विश्रुताय महे महिनमो भरध्वमान् घोष्यम् समसानाय साम येनानः पूर्वे पितरः पदज्ञार्थम् तो अङ्गिरसोगा अविन्दन् इन्द्रस्याङ्गिरसाम् श्रेष्ठौ विदक्षरमातनायाय धासिम् बृहस्पतिर्भिनदत्रिम् विरग्गास्वस्त्रियाभिर्वावसन्तनराः सष्टुभासस्तु भासप्तविप्रैः सुरेणाद्रिम् शरण्यभिः पलिगमिन्द्रचक्रफलम् प्रवेण दरजोदशग्नैः नानो अङ्गीरोभिर्दस्त्वविमरुषसा सूर्येण गोभिरन्धाः विभूम्या अप्रथयैन्द्रसानो जीवोरजमुपारमस्तभायः तदुप्रयक्षतममस्य कर्म दस्मस्य चारूतममस्य दन्ताः बह्वरे यदुपरापिन्नन्मध्वन्नसो नद्या अष्टदस्रः विदायोरे धनजासनीने अयास्यस्तवमानेभिरक्तैः भगोरमेणे परमेभ्यो मन्नधारयत्रोदसी सुदंसाः परिभूमा विरूपे पुनर्भुवा युवती स्वेभिरेवैः कृष्णेभिरक्तोषारुषद्भिर्वपुर्भिराचरतो अन्यान्या वनेभिरख्याम् स्वपश्यमानस्तु नर्दाधारसवसासुदंसाः आमासु चित्तधिषे भक्वमन्दः पयकृष्णासुरुषद्रोहिणीषु सनात्सनीया अवनीयराक्षन्ते अमृताः सहोभिः गुरुसहस्राजनयो नमत्नीर्ध्रुवस्यम् निष्पसारो अक्रायानम् नायुभो नमसारव्यो अर्कैर्वासूयमो मतयो दस्पदद्रुः पतिर्न पत्नीरुषतीरुषन्तम् स्पृशन्ति पादवदामन्मनीषाः तना देवतपरायोगभस्तो रक्षीयन्तेनोपादस्यन्ति तस्मा युवासिक्रतुमा इन्द्रधीरस्य क्षासजीवस्तमानस्य जीभिः नायते गोदामयेन्द्रणव्यमतक्षब्रह्मा हरियोजनाय नीथाय नष्टवदारणोधा प्रातर्मक्षूद्यावदुर्जगन्यात् त्वम् महामिन्द्रयो हदुष्मेऽद्यावायज्ञानः पृथिवी अमेधाः यद्यते विश्वानिरयस्तिरभ्वाभियादृढासः किरणानैयन् आयद्धैन्द्रविव्रता वेराते वज्रम् जलिता वाक्पोद्धात् येनाविहर्यनक्रतो अमित्रान् पुरयज्ञादिपुरोधपूर्वीः त्वम् सत्यैन्द्रधृष्टुरेतान् त्वम् भुक्षाणर्यस्त्वम् षाट्
ते सुताहन् संहत्यलिङ्गज्योतिस्तथा वृत्रम् यद्वज्रन्मृडकर्मन्नुघ्नाः यद्धारूरर्णवनः पराचेर्विदस्योऽन्यो नावकृतो वृथाषात् संहत्यदिन्द्रारीषण्यम् दृढस्य जन्मत्तानामजुष्टौ या अस्मदाकाष्ठा अर्वदेवधनेव वज्रम् स्मदित्यमित्रान् त्वां हत्यदिन्द्रान्यसातौ स्वर्मीलेन न आजाहवन्ते सहस्रधामय्यमागमर्यभूतिर्वाजेष्वदशाय्याभूत् हत्यदिन्द्रसप्तयुध्यन्मुतो वज्रम् पुरुपुत्साय दर्दः वृथा घोरा जन्मनीवः पूरवेगः न इन्द्रदेव चित्रामिषमापो न पीपयः परिज्मन् यासूरप्रत्यस्मभ्यम् जंसित्मनमूर्धम् न विश्वधक्षरध्यै अपारितैन्द्रगोतमे भद्रह्माण्योक्ता नमसाहलिभ्याम् संवाजमाभराणः प्रातर्मक्षूभ्रियावसुजनुन्यात् पृष्ठे सद्धाय सुमघाय वेधते नोधस्तमृत्तिम् प्रभरावरुद्भ्याः अपो नधीरो मनसानुहस्यो गिरस्तमञ्जे विदधेष्वाभुवाः ते यज्ञिरे दिवरिष्वासमुक्षणो रुद्धस्य मर्या असुरा अरेपसाः भावकासस्तु च यसूर्यायिव सत्त्वा नो नद्दक्षिणो घोरवर्पसः युवानो रुद्रा अजरा अवोघ्नो अपवक्षुरद्वीगावः पर्वता इव गृहायज्ञस्वा भुवनानि पार्थिवा प्रत्यावयम् देव्यानि भज्मनाः चित्रे रञ्जगर्वपूर्णेव्यम् च ते वक्षस्तरुक्माम् अधीये दिने शुभे अंसेष्पेषाम् निवेमिक्षवृष्टयस्ताकञ्जज्ञिरे शुद्धया दिवो नराः ईशानकृतो धुनयो निषादसो वाताम् विद्युदस्तमेषीभिरक्रत दुहञ्जोधर्दिव्यानि धूतयो भूमिम् बिन्वन्दिमया सा परिग्रयः इन्द्रम् जपो मरुतस्तुतानवः पयो घृतवद्विदधेष्वाभुवाः अत्यन्नमिहे विनयन्ति वाजिनमुत्सम् जहन्ति स्तनयन्तमक्षीतम् मयिकासो माजिनश्चित्रभानवो गिरयो नस्पतवसो रघुष्यताः मृगायीव हस्तिनः खाददावनाय दारूणीषु तवीषीरजिह्वम् शृङ्गायीव नानदचित्रचेतसः पिशायीव सुपिशो विश्ववेदसः तपोजन्मम् दत्पृषादेभिर्षिभिश्चमित्रवादश्चवदायी मन्यवः रोजसी आवदता गणश्रियो नृणादस्तूरास्तवदाहि मन्यवः आवन्धुरेष्वमजन्नदर्शदा विद्युन्नदस्थौ मरुतो रथेषु वः विश्ववेदसो ऋजिभिः समागतस्तम् विश्वासस्तवे
अस्तानयिषम् दधिरेकभस्योरणन्तचक्ष्मारुषाखादयो नराः हिरण्ययेभिः पविभिः पयो वृधमुज्जिघ्नन्तापथ्यो ओणपर्वतानि मघायासस्वसृतो ध्रुवच्युतो दध्रकृतो मरुतो भ्राजदृष्टयः धृकम् पावकम् वनिलम् विचर्षणिम् रुद्रस्य सोनुम् भवसा गृणीमसि रजस्तुरम् तव सम्मारुतम् जलमृजेषिणम् मृगाणम् सत्तमश्रिये प्रणोदमर्थस्तमसाजनाम् अतीतस्थम् वा भूतिमारुतो यमावता अर्वध्यर्वाजम् भरते धनागृहीयारक्षम् क्रतुमाक्षेति पुष्यति तर्कृत्यम् मरुदः प्रत्सुदुष्टरम् द्युमन्तम् दुष्मम् मघवत्सुधत्तर स्मृतमुख्यम् विश्वदर्शनिम् तोकम् पुष्णे वतनायम् सतम् हिमाः नो स्थिरम् मारुतो वीरवन्तमृजेषाहम् दयमस्मासु धत्ता परस्मृणम् सजिनम् सुशुभांसम् प्रातर्मक्षोध्यावसुज्जगण्याय अश्वारदायम् गुहाचलम् तम् नमो युजानम् नमो वहन्तम् राधीराः पतेरणग्मन्मुपत्तासीदन्विश्वेजत्राः ऋतस्य देवा अनुव्रता गर्भवत्तरष्टज्योर्नभूमा वर्धन्ते मामः पण्वासुजस्य कृतस्य यो नागर्भे सुजातम् पुष्टिर्नरन्वाक्षिजन्न पृथ्वी गिरिर्न भुज्मक्षोदो न शम्भो अत्यो नाज्ञम् स्वर्गप्रदत्तस्मिन् धर्मक्षोदत्मयीम् वनादे रामिः सिन्धूनाम् भ्राते भस्मस्रामिभ्यान्नराजापरामन्यत्ति यद्वादजूतो वनाव्यस्तादग्निर्हदातिरोमा पृथिव्याः पदसित्यब्सहंसोनसीदम् कृत्वा चेतिष्ठोऽभिसामोषद्भुत् सोमो न वेदार्धः प्रजातः पशुर्नसि स्वा विभर्धूरेभाः तयेन चित्रासूरो न धन्विरायन्न प्राणो नित्यो न सूनुः तत्पानभोर्निर्मनासिडक्तिपयो न धेनुर्विभावा राधारक्षे ममो कोलरण्डोयवो न भक्वो जेता जनानाम् ऋषेन्दस्तुभ्वा विक्षुप्रशस्तो वाजीन प्रीतो मयो दधाति दुरोगदो चक्रदुर्ननित्यो जाये भयो नापरम् विश्वस्मै चित्रो यदभ्राक्षेदो न भिक्षुरथो न रुक्मी एषः समत्सु तेनेव दृष्टामन्दधास्यन्तर्नदित्येष प्रतीका यमो जातो यमोजनित्वम् जारः कनीनाम् पतिर्जनीनाम् अम्बश्चराधाः भजम्बसत्यास्तन्नगावो नक्षन्दयिद्धम् इन्धम् नक्षोदः प्रणीतीरैरोन्नमम् जगाभस्वा अर्धजीके
वनेषु यायुर्मत्तेषु विश्वो व्रीडीते सृष्टिं प्रागेवाजुर्यम् क्षेमो न साधुक्रधुर्न भद्रो भुवस्वधीर्होदाहव्यमाटे हस्ते दधानो नृम्ना विश्वान्यमे देवान् गुहानिषीदन् इदं देवत्र नरोधियन्धारो यत्कष्टान् मन्त्रान् असंसन् अजो रक्षाम् दाधारा पृथिवीम् हस्तम् भद्याम् मन्त्रेभिस्तत्यैः प्रियापदानि पश्वो इवाहि विश्वायोरग्ने गुहागुहङ्गाः यैञ्चिकेतगुहा भवन्तमायस्तथा दधारामृतस्य दिये चिरुदम् कृतासवन्तादित्वसूनो निप्रभावाजास्मै दियो वेणुत्सुरोधन्महेतो न प्रजामुत प्रसूष्वन्तः चित्तिरपान्तमे विश्वायस्तद्मे मधीराः सम्मायाचक्रुः ेनन्नुपस्थाद्दिवम् पुरन्नस्तादश्चरथमक्तोऽन्योर्नोत् परिजदेषामेको विश्वेषाम् भुवद्देवो देवानाम् महित्वा आदित्ये विश्वे कृतम् दृढन्तजुष्टाद्यद्देव जीवो जनिष्ठाः भजन्त विश्वे देवत्वम् नाम ऋतम् समन्तो अमृतमेवैः ऋतस्य प्रेषा ऋतस्य धीतिर्विश्वायुर्विश्वे अपांसि चक्रुः तस्मभ्यम् दासाद्यो वादे शिक्षात् तस्मै दिक्त्वा निलिन्दायस्वा ओदानिरक्तो मनोरपत्ये स जिन्वासाम् पतीरयीनाम् इच्छन्तरेतो विधस्तनोषुतम् जानतस्मै रक्षैरमूलाः विदन्न पुत्रात्कृतम् निरन्तरोषण्ये अस्य साधम् दुरासाः विराय और्भोद्वरः पुरुक्षः पिपेशनाकम् प्रभिर्दमूनाः शुक्रस्तु शुक्वाषो न चारः पप्रासमीचीलिमो न ज्योतिः परिप्रजादकृत्वा बभूथ भुवो देवानाम् पिता पुत्रस्यन् एषा अदृक्तो अग्निर्बीजानन्नो धर्मगो नाम् स्वात्मा पितॄणाम् जनेन सेव आभूर्यस्तम् मध्ये निषत्तो रङ्गो दूरोणे पुत्रो न जातो रङ्गो दूरोणे भादीन प्रीतो विशो विदारीत् विशो यदक्वेन्द्रभिस्तनीनाग्निर्देवत्वा विस्मारण्यस्याः अगिष्टयेतामीनम् जगद्भ्यो यथेभ्यः सृष्टिम् जगत्ता तत्तु देदम् सोयदहम् समानेन्द्रभिर्यद्युक्तो विवेरपांसि पुरो न जारो विभाभोष्णः सञ्ज्ञातनोपस्थिते ददस्मै मनावहम् दोदुरोऽजृण्वन्नवन्तविश्वे स्वार्थिसीके अनेम पूर्तिरन्यो मनीर
ईशा अग्निः सुलोको विश्वान्यस्याः मारेव्यानि मृदाति कृत्वा नामानूढस्य जनस्य जन्म गर्भो यो अपाङ्गर्भो मनानां गर्भस्तस्मादां गर्भस्तरथा अद्रौजस्मान्तर्दूरो ने विषान्न विष्णो अमृतस्वाधीः तर्हि क्षमावाग्निरयीनां सद्यो अस्माकं सूक्तैः एताजीयित्नो भूमानिपाहि देवानां जन्ममर्तांश्च विद्वान् वर्धान्यं पूर्वीः क्षपो विरूपास्तादुस्तरदामृतप्रवीतम् अराधिहोदास्मा अन्विणक्तन्वन्विस्वान्यपांसि सत्या घोरप्रदस्तिं वने विधिते फलं तविश्वे भयं स्वर्णः निर्तानः पुरुत्रादवर्यं वितन्नयुम्ने निवेदो भरन्त साधन्नकृद्मुनस्ते वसूरो जाते भीमस्पेटः समत्सु उपाप्रयन्वन्नुसतेरुहं पतिर्न नित्यं जनायस्तनीनाः उदारस्यामीमरूढीमयुष्णां चित्तमुच्छन्ति मुरदन्नगावाः देवचदृढा पितरो न मुख्यैरद्रिं मृजन्नङ्गीरसोरवेन चक्रर्दिवो बृहतो पातुमस्मे अहस्तर्मिविदुः प्रेतुमुस्राः तदन्मृतं धनयन्नस्य धीतिमादिधन्योदिनिष्पो वो विभृत्नाः अदृश्यन्ते रपसो यन्त्यच्छा देवाञ्जन्म प्रजसा वर्धयन्ति असीद्यकीं विभृतो माधुरिस्मा गृहे गृहे श्वेतोजेन्यो भूत् आदीं प्राज्ञेन स ईयसे स चासन्नाधूत्या अमृगवानो विवाय महेयत्मित्रयीं प्रसं जिवेकरवत्सनप्रसन्यस्ति विद्वान् विजलस्तादृढदादिद्युमस्मै स्वायां देवो दुहितहितृषिन्धात् समायस्त्वभ्यन्तमाविभाति नमो वादासादु शतो अनुद्योने अग्नो अग्नेवयो अस्य द्विवर्हाय सद्राय सरथं यञ्जुनाति अग्निं विश्वा अभिवृक्षस्नजन्ते समुद्रं न स्रवतः सप्तयज्ञैः अजामिभिर्विचिकितेवयो न विदा देवेषु प्रमादिन्ति कित्वान् आयजिरे द्रवतिन्ते जानच्छुचिरे तोनिषिक्तं जौरभीते अग्निः श्रद्धमनपत्यं युवानं स्वाढ्यं जनयः सूदयच्च मनोनयोध्वनस्तज्ञयेत्येकः सत्नासूरो भस्मायीशे राजानामित्रावरुणा सुपाणी मोषप्रियममृतं रक्षमाणा मानो अग्ने रक्षा विद्यानि प्रमर्शिक्षा अभिविदस्तविस्तन् नभो न
रूपञ्जरिमामीनाति पुरादस्याः अभिसस्तेरधीः वेदस्वस्मदस्तर्हस्ते दधाः नो नर्या पुरूणि अग्निर्भूमत्रैपदीरयीनानो अमृतानि विश्वा अस्मे वत्सं वरिणन्दं न विन्दन्निच्छन्दो विश्वे अमृता अमूराः श्रमयुवः पदव्यो धियन्तास्तस्त्वप्रदे परमेयात्मग्नेः तिस्रो यदग्ने शरदस्त्वा विच्छुतिम् कृतेन सुजायस्तपर्याय नामानि चित्तधिरे यज्ञयान्यसूदयन्तदन्ताः सुजाताः आलोदर्गी बृहती वेमीदानाः प्ररुद्र्याय भृगे यज्ञयातः यन्नर्तो नेमधीता जिगित्वा रज्ञम् पदे परमेतस्तिवांसम् भिग्नुपत्नीमन्तो नमस्यन् निरक्षमाणाः निःस्रप्तयद्गुह्यालित्ययप्रदावीदन्नीतालिक्यासः देवी रक्षन्ते अमृतम् सजोरा भगवन्तस्थात्रे जवाहि विद्वानग्ने वयनानिक्षितीनाम् जानुषो दीपसेदाः अन्तर्विद्वान् रध्वनो देवयानानतम् दूतो अभवो हविर्वाणे वाद्यो दिव आसप्तयक्रीरायो दुरोर्यज्ञादारम् विदर्गव्यम् शर्मादृढमूर्पञ्जेनानुकम् मानुषे भोजदेविष आये विश्वास्मर्त्यानि तस्तक्कन्मानासो अपृथक्ताय घातम् महामनद्भिः पृथिवीविदस्ते माता पुत्रेण दीर्घाय सेवेः अधिश्रियम् विदधस्तारोमस्मिन् विलोय दक्षीरमुदानन्दन् अध्यक्षरन्ति सिन्धवो न सृष्टाः प्रणीतीरग्ने अरूढीरजानन् यजर्नयः पीतृभित्तोपयोधाः सुप्रणीतिस्त्रियुषोणसासुः श्योणसीरति धन्नप्रेणानोः ते वदत्ना विधतो विचारीः देवो न यस्य पिता सत्यमन्मा कृत्वानि वादिवृजनानि विश्वा प्रशस्तो अमजन्न सत्य आत्मेव सेवो निधिरायो भूत् देवो न यः पृथिवीम् विश्वधायामुपक्षेति हितमित्रो न राजा पुरःसदश्रमसदो न वीरा न भद्यापतिनुष्टे बनारी तन्त्वानरोदमहानित्यमिद्धमग्ने सुजन् दक्षिणिषुध्रुवासु अधिर्युम्नम् निदधुर्भोज्ञस्मिन् भवा विश्वाय धरुणारयीणा विवृक्षो अग्ने मघवानो अस्तर्विशूरयो दधतो विश्वमायोः तमेव वाजम् समिधे
भक्ताः परावतः सुमतिम् भिक्षमाणाभिसिन्धवः समयासस्तुरद्रिणिम् ते अग्ने सुमतिम् भिक्षमाणादिविश्रमोदधीरेधियाः च चक्रगृहदाविरूपे कृष्णम् च वन्नमरुणम् च सन्धुः राजे मत्तान् सुषूतो अग्ने ते स्याममघवानो भजम् च छाये भविस्वम्भुवानम् निरक्ष्यामप्रिया रोदसी अन्तरिक्षम् अर्वद्भिरग्ने अर्वदो नृभेन्द्रे वीरैर्धीरान् भानुयामात्मोदाः ईशानाथः पितृभित्तस्य राजो विशोरजस्य दहीमानो अस्यो येन ते अग्नमुजुषानि वेधो जुष्टानि सन्तुमनसे हृदे च राजसुराजमन्ते हिश्रवो देवभक्तम् दधानाः वप्रयन्तो अध्वरम् मन्त्रम् भोजे माग्नये आरे अस्मे च शृण्वते यस्मिः तेषु भूर्यस्तम् दग्मानासु दृष्टिषु परक्षदासुषे गयम् उतब्रुवन्तु धन्तममुदग्निर्वृत्तहाजनि धनम् जयोरणे रणे यस्य दूतो अशिक्षये रेषि हव्यानि वीतये यस्मत्कृणोष्यद्भरम् तमित्सु हव्यमम् गिरस्तु देवम् सहसोयोः जनाहुस्सु वर्षम् आशवासिता इह देवामुपप्रशस्तये हव्यासुश्चन्द्रबीजये अयोरोपब्धिरश्च सृष्टे रथस्य कश्चन जगज्ञेयासि दूत्यम् ओतो भाज्यक्रयोभिपूर्वस्मादपरः ददास्वा अग्ने अस्तात् उदज्युमत्सिवीर्यम् बृहदग्ने विवाससि देवेभ्यो देवदासुषे सप्रथस्तमम् वचो देवप्सरस्तमम् हव्यायुक्पान आसनि अथाते अङ्गिरस्तभाग्ने मेधस्तमप्रियम् गोदेव ब्रह्मदानसि तत्से जामिर्जनानामग्ने गोधास्वद्वरः कोहकस्मिन्नसि स्मृतः वन्द्यामिर्जनानामग्ने मित्रोऽसि प्रियः सखासखिभ्यैर्याः यजानो मित्रावरुणा यजा देवा बृहत् अग्ने यक्षिस्वन्दमम् आधौपे धर्मनसो वराज भुवनग्ने सन्तमाकामनीषा ओवाजज्ञैः परिदक्षम् तापकेन माते मनसा दासेम यज्ञैः होदानिगाधस्तु पूरयेतो भवानः अवतान् त्वारोदसी विश्वमिन्वेयामहेसौ मनसाय देवान् प्रसु विश्वान् रक्षसो दक्षज्ञे
भवायज्ञानामभिषत्तिपावा अथावहसोमपतिम्भरिभ्यामादित्यमस्मे चतुर्मासुताम्ने प्रजामतामत्रसामन्धीरासा च भुवे निजसत्सीह देवैः देशीहोत्रमुतपोत्रम् यजत्र बोधिप्रायन्नर्जनिधर्मसूनाम् तथा विप्रस्य मनोषो हविर्भिर्देवाम् अयजः कविभिः कविस्तम् देवाहोदस्तस्य सरत्वमध्याग्ने मन्त्रया जुक्तायजस्व तथा देवाग्नयेकास्मै देवदृष्टास्य देभाविनेगीः यो मर्त्येष्वमृतरता बाहोतायजिष्ठजित्कृणोति देवान् यो अध्वरेषु सन्तमृता बाहो दातमो नमोऽभिरावृणुध्वम् अग्निर्यद्वेर्वक्ताय देवान् सुजाबोधादिमनसा यजाति तैक्रतस्तमर्यस्तसाधम् मित्रो न भूतद्भूतश्च रचीः सम्मेधेन प्रथमम् ते भयन्ते निसमुपब्रुवते दस्ममारीः स नो नृणाम् कृतमोर्जादाः अग्निर्गिरो वसावेतु धीतिम् तन्नादये भगवानस्तविष्टामानप्रसूताययन्तमन्म देवाज्ञर्गोतमेभिर्वृता भावित्रेभिरस्तोष्टजातवेदाः सर्येषद्युम्नम् वीवरसारन्द्रवृष्टिम् जातिजोषमादिहित्वान् अभित्वा गोतमगिराजातवेदो विदर्शने दुम्नैरभिप्रणो नुमः तमुत्वा गोतमो गिरा राजस्कामोऽनुपश्यति दुम्नैरभिप्रणो नुमः तमुत्वा वाजसातममङ्गिरस्वद्धावामहे दुम्नैरभिप्रणो नुमः तमुत्वा वृत्रहन्तमञ्जोदस्योऽम्रवधूनुषे दुम्नैरभिप्रणो नुमः अवोच बर्हूगणा अग्नये मधुमत्पचाः दुम्नैरभिप्रणो नुमः हिरण्यये घोरजसो विधारे निर्पातजिभद्रजीवान् सुजिभ्राजा पुषसो न वेदायसस्वतीरभस्युभो न सत्याः आदेषु पर्णा अविनन्तान् देवैः कृष्णो नो नापर्षभोजशीलम् शिवाभिर्नस्मयामानाभिराघात्पदम् विनिरस्तनयन्त्यभ्रा यदि मृदस्य पयसा प्रिया नो नयन् मृदस्य पतिभिरजिष्टैः पर्यमामित्रो वरुणः परिज्मात्पदम् वृन्ध्यन्तुकारस्य योनौ अग्नेवाजस्य गोमतयीशानस्तहसो यः अस्मे भेहि जातवेदो महिस्रवाः सजीशानो वरुष्ठविरग्निरीडेन्यो गिरा देवदस्मभ्यम् कुर्वणीकजीजिः
क्षपोराजन्मतत्मनाग्नेवस्तो ऋतोषदाः सदिग्मजम्भरक्षसोदः प्रति अग्नभूतिभिर्गायत्रस्य प्रभर्मणि विश्वासुधीषु वन्द्य आनो अग्नेरिम्भरसत्रादाहं वरेण्यम् विश्वासुभृत्सु दुष्करम् आनो अग्ने सुचेतुनारयम् विश्वायोपोषदम् माघ्रीकन्धे जीवसे प्रभूतास्तिक्मसो जिषे वाचो गोतभाग्नये धरस्वतम् नयुर्गिराः यो नो अग्नेभिरा सत्यन्ति दूरे पदीष्टरः अस्माकमिदृशे भव सहस्राक्षो विजर्षणिरग्निरक्षाम् दिशेधति भूतागृणीत बुद्ध्याः निद्राहितो मयिन्मदे ब्रह्मा चकारवर्धनम् स्वपृष्ठवज्रिन्नो जाता पृथिव्या निःसृता महिमर्तन्ननस्वराज्यम् सत्त्वामदृढापदः सोमस्येनाभृतस्तुतः येनाभृत्यम् निरभ्यो जगन्थ वज्रिन्नो ददार्थन्ननस्वराज्यम् प्रेयभीः धृष्टैन ते वज्रो नियंसते इन्द्रगृह्णम् हितेशपोहनो भृत्रञ्जया अवोष्टन्ननस्वराज्यम् वीरेन्द्रभूम्या अधिभृत्रञ्जघन्तयर्दिवः वृतामरुत्मतीरवजीवधन्या इमा अवोष्टन्ननस्वराज्यम् इन्द्रो वृत्रस्य शोधतस्सानुम् वज्रेण हीलिकः अभिक्रम्यावजिघ्नते वस्वर्माय शोधयन्नर्चन्ननुस्वराज्यम् अधिकारो निजिघ्नते वज्रेण शतपर्वणा अन्धानयिन्दो अन्धदस्तहिभ्यो गातुमिच्छत्यन्ननस्वराज्यम् इन्द्रजभ्यमिदत्रिमानुत्तम् वज्रिण्डीयम् यद्भज्यम् भाजिनम् मृगन्तमुत्तम् भाजयावधीरत्यन्ननस्वराज्यम् वज्रासो अस्तिरन्नवसिन्नाव्या आनो महत्त इन्द्रवीर्यम् भावोस्ते बलम् गिरमत्यन्ननुस्वराज्यम् सहस्रम् सागमच्चतपरिष्टो भतमिन्द्रतिः सचैनमन्वनो न भुरिन्द्राय ब्रह्मोऽद्यतमच्चन्ननस्वराज्यम् इन्द्रो वृत्रस्य च वीशीम् निरहन् सहसातः महत्तदस्य पुंस्यम् वृत्रम् जघन्वासृजदर्चन्ननस्वराज्यम् इमे चित्तव मन्यवे वेदे धियसामहि यदिन्द्रवज्रन्नो जसा वृत्रम् मरुद्भावधीरच्चन्ननुस्वराज्यम् तमेव सालकम् यदेन्द्रम् वृत्रो विलीभयत् अभ्येनम्
वज्रायतस्तहस्रभृष्टिरायताच्चन्दनस्वराज्यम् यद्वृत्तम् तव शासनिम् वज्रेण समयोधयः अलीमिन्द्रजिघाम् कृतो जीविते मध्वदेशवोच्चन्दनस्वराज्यम् अभिष्टने ते अद्रिपो यस्सा जगश्चरेजते पष्टाजित्तव मन्यव इन्द्र मे विद्यते धियाच्चन्दनस्वराज्यम् धीमसीन्द्रम् को वीर्या परः तस्मिन् ब्रह्ममुदक्रतुम् देवामोदाम् विगन्धधुरच्चन्दनस्वराज्यम् रामगर्भामनुष्ठिता दध्यन्धियमत्राता तस्मिन् ब्रह्माणि पूर्वसेन्द्रवुक्तादमद्महार्चन्दनस्वराज्यम् भद्रन्नो अभिवादयमनाः महस्वाजिभूते मध्ये हवामहे समाजेषु प्रणो विदते अधिवीरसेन्योऽसि भूरिवरादतिः अधीयभ्रष्टजित्कृताय यमानाय शिक्षति सुन्वते भूरि ते वसु ऋतुधीरत आजयो धृष्णवे धीयते धनाः युक्ष्वामदच्युताहरीकम् वनस्तम् वसो दधोऽस्मान्द्रवसो दधः धृत्वा महान् भीमावावृधे समाः श्रियऋष्वमुपानयोर्निधिप्ते हरिवान् दधे हस्तायोर्वज्रमायसम् आपप्रोपार्थिवम् प्रजोपद्दधे रोचनादिः नत्वावान्यन्द्रकश्चन न जातो न जानिष्ठते दिविश्वम् ममक्षिषा सो अर्यो मर्तभोजनम् वनाददादिदासुषे इन्द्रो अस्मभ्यम् विभजा भूति ते वसु भक्षीयत भराधतः मले मदेहिनो दधिर्यूथा गवामृजुक्रतुः सङ्ग्रेभाय पुरुषतो भाया हस्त्यावसूचिजीराय आभारा आदयस्वसुते स चासमसे सूरराधसे यित्वा पुरोवसुमुपकामान् सृत्मनेषानो हिता भावा एते च इन्द्रजन्तवो विश्वम् पृष्ठन्ति वाक्यम् अन्तर्हित्यो जनानामर्यो वेदो अदाशुभ्याम् तेषाम् नो वेद आभरा उपोषश्रेणिरो मघवन्मातधायिव यदा नः सूत्रदामगष्टरादर्थया धयिज्यो जान्निन्द्रते हरी मक्षन्नमीमदन्तह्यव प्रियाधूषणा अस्तोषणस्वभानभो मित्राणविष्टजापतीयो जान्निन्द्रते हरी
भजं मघवन्वन्दिषीमहि प्रणोनं पूर्णवन्धुरस्तुतो जाहिवसा अनुयोजान्विन्द्रते हरि सकातं मृगानं रथमधिदिष्टादिगोविदम् पात्रं हालियोधनं पूर्णमिन्द्रजियोजान्विन्द्रते हरि युक्तस्ते अस्तु दक्षिणभुतसव्यस्य चक्रतो तेन जायामुपप्रियां मन्दानो यात्यन्दसो योजान्विन्द्रते हरि युरज्मीते ब्रह्मणा केशिना हरि उपप्रयाहितधिकेकभक्त्योः उत्वासुकासो नभता मन्दिरः पूर्णन्वान् वज्रेन् समपत्यामलः अश्वामति प्रथमो गोषु गच्छति शुक्लावीरिम् प्रमत्यस्तभोदिभिः तमित्रेण क्षिवसो नाभवीयसा सिन्धुमापो यथाभिगो विचेदनः आपो न देवीरुपयन्ति होत्रियामः पश्यन्ति विततं यथा रजाः राजैर्देवादः प्रणयन्ति देवयं ब्रह्मप्रियम् दोषयन्ते वराजीव अधिद्वयो रदधा उच्चा अम्बरो यश्रूजानि सुनाजातमर्यताः असंयत्वा प्रवेदे क्षेति पुष्याति भद्रा सत्निर्यजमानाय सम्पदे आदङ्गीनाः प्रथमं दधिरेव जिह्वाग्नायः संज्ञातेषु कृत्यया सर्वं प्रणेस्तमविन्दन्त भोजनमस्वावन्तं गोमन्तमामनुष्याः यज्ञेरधर्वाः प्रथमः पथस्तते ततः सूर्यो प्रतपावेन आजानि आगायजुसनाकाव्यस्तजायमस्य जातममृतं यामहे हरिर्वायस्वपत्याय विद्यते को वा श्लोकमाघोषते दिवि रावायत्रपदाधिकारुरुक्ष्या हस्तस्येदिन्द्रो अभिवितेषु रण्यति అమ్మ దయ ఉంటే అన్నీ ఉన్నట్టే. శ్రీ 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 లలితా త్రిపుర సుందరి పీఠం సింహాచలం.